श्रीगुरुभ्यो नमः। हरिः ॐ। अतो देवावन्तनो यतो विष्णुर्विचक्रमे पृथिव्याः सप्तधामभिः इदं विष्णुर्विचक्रमे त्रेधा निदधे पदं समूढमस्य पांसुरे त्रीणि पदा विचक्रमे विष्णुर्गोपा अदाभ्यः अतो धर्माणि धारयन् विष्णोः कर्माणि पश्यत यतो व्रतानि पस्पशे इन्द्रस्य युज्यः सखा तद्विष्णोः परमं पदं सदा पश्यन्ति सूरजाः दिवे एव चक्षुरातातं तद्विप्रासो विपन्यवो जागृवां सस्समिन्धते विष्णोर्यत्परमं पदं विष्णोर्नुकं वीर्याणि प्रवचं यः पार्थिवानि विममे रजांसि यो अस्कभायदुत्तरं सधस्थं विचक्रमाणस्त्रेधोरुगायः प्रतद्विष्णुस्तवते वीर्येण मृगो न भीमः कूचरोगीरिष्ठाः यस्योरुषु त्रिषु विक्रमानेष्वधिक्षयन्ति भुवनानि विश्वा प्रविष्णावे शूषमे तुमन्नागिरीक्षिता उरुगायाय वृष्णे य इदं दीर्घं प्रजातं सधस्थमेको विममे त्रिभिरित्पदेभिः यस्य त्रिपूर्णा मधूना पदान्यक्षीयमाणा स्वधया मदन्ति य उत्त्रिधातु पृथिवीमुतद्यामेको दाधार भुवनानि विश्वा तदस्य प्रियमभिपाथो अस्यान्नरो यत्र देवयवो मदन्ति उरुक्रमस्य सखि बन्धुरिच्छा विष्णोः पदे परमे मध्व उत्साह तावां वास्तो अन्युष्मसि गमध्ये यत्र गावो भूरि शृङ्गा अयासाः अत्राह तदूरुगायस्य वृष्णः परमं पदमवभाति भूरि प्रवः पान्तमन्धसोऽधियाजते महेशूरा विष्णवे चार्चत या साधूनि पर्वतानामदाभ्यामहस्तस्थतुरर्वतेव साधुना त्वेषमित्था समरणं शिमीवतोरिन्द्रा विष्णोऽसुतपावामुरुष्यति यामर्त्याय प्रतिधीयमानमित्कृशानोरस्तोरसनामोरुष्यथाः ताजेयं वर्धन्ति मह्यस्य पुंस्यन्निमातरा आनयतिरेतासे भुजे दधाति पुत्रो वरं परं पितॄणाम तृतीयमधीरोचने दिवः तत्तदिदस्य पुंस्यं गृणीमसीनस्यत्रातुरा वृकस्यामीळुषाः यः पार्थिवानि त्रिभिरिद्विगामभिरुक्रमिष्टोरुगायाय जीवसे द्वैजिदस्य क्रमाणे स्वदृशो भिख्याय भुरण्यति तृतीयामस्य न किरादधर्षति वयश्च न पतयन्तः पतत्रिणाः चतुर्भिः साकन्नवतिं च नामभिश्चक्रन्न वृत्तं व्यतीङ्ग्रवीविपत् बृहच्छरीरो विमिमानऋक्वाभिर्युवा कुमारः प्रत्येत्याहवम् भवामित्रो न सेव्य घृतासूतिर्विभूतद्युम्नये भया सप्रथाः अथा ते विष्णो विदुषा चिदर्ध्यस्तोमो यज्ञश्चराध्यो हविष्मता यः पूर्व्याय वेधसे न वीयसे सुमज्जानजे विष्णवेददाशति यो जातमस्य महतो महिब्रवत्से दुश्रवोभिर्युज्यञ्चिदभ्यासत् तमस्तोतारः पूर्व्यं यथा विदर्तस्य गर्भं जनुषा पिपर्तन आस्य जानन्तो नाम चिद्विवक्तनमहस्ते विष्णो सुमतिं भजामहे तमस्य राजा वरुणस्तमश्विना क्रतुं सचन्तमारुतस्य वेधसाः दाधारदक्षामुत्तममहर्विदं व्रजं च विष्णुः सखीवाङ् अपोर्णुते आयो विवाय सचथा आय दैव्य इन्द्रा आय विष्णुः सुकृते सुकृत्तारः वेधा आजिन्वत्रिषधस्थ आर्यामृतस्य भागे यजामातमभजत्
संवाङ्कर्मणा समिषाहि नोमीन्द्रा विष्णो अपासस्पारे अस्य जुषेथा यज्ञन्द्रवीनं च धत्तमरिष्टैर्णः पथिभिः पारयन्ता या विश्वासाञ्जनितारामतीनामिन्द्रा विष्णो कलशासो मधाना प्रभाङ्गिरः शस्यमाना अवन्तु प्रस्तोमासो गीयमानासो अर्कैः इन्द्रा विष्णो मदपति मदानामासो मय्या तन्द्रवीणो दधाना संवामञ्जन्त्वक्तुभिर्मतीनां संस्तोमास शस्यमानास उक्थैः आभामश्वासो अभिमातिषाः इन्द्रा विष्णो सधमादो वहन्तु जुषेथां विश्वाहवनामतीनामुपब्रह्माणि शृणुतङ्गिरो मे इन्द्रा विष्णो तत्त्वामजाय्यं वां सोमस्य मदा उरुचक्रमाथे अकृणुतमन्तरिक्षं वरीयो प्राथतं जीवसे नो रजांसि इन्द्रा विष्णो हविषा वावृधानाग्रा अद्वाना नमसारातहव्या घृता सुती द्रवीणं धत्तमस्मे सामुद्रस्थः कलशः सोमधानाः इन्द्रा विष्णो पिबातं मध्वो अस्य सोमस्य दस्रा जठरं प्रणेथाम् आवामन्धांसि मधिरान्यग्मन्नुपब्रह्माणि शृणुतं हवं मे उभाजज्ञथुर्नपराजयेथेन पराजिज्ञेकतरश्च नैनोः इन्द्रश्च विष्णो यदपस्पृथेथां त्रेधा सहस्रं वितदैरजेथां परो मात्रया तन्वा वृथा ननते महित्वमन्नश्नुवन्ति उभे ते विद्मरजासि पृथिव्या विष्णो देवत्वं परमस्या वित्से न ते विष्णो जायामानो न जातो देवामहिम्नः परमन्तमाप उदस्तब्धा नाकामृश्वं बृहन्तं दाधर्थप्राचीं ककुभं पृथिव्याः इरावती धेनुमतिः भूतं सूयवसिनी मनूषेदशस्या व्यस्तब्धा रोदासी विष्णवेते दाधर्था पृथिवी मभितो मयूखैः उरं यज्ञाया चक्रथुर्लोकं जनयन्ता सूर्यमुषासामग्निं दासस्य चिद्वृषशिप्रस्या माया जघ्नथुर्नरा पृथनाज्येषु इन्द्रा विष्णो द्रंहिता शम्बरस्य नवपुरो नवतिं चष्णथिष्टम् शतं वर्चिनः सहस्रं च साकं हथो अप्रत्यसूरस्य वीरान् इयं मानीषा बृहति बृहन्तो रुक्रमा तवसा आवर्धयन्ति हरेवां स्तोमं विदथेषु विष्णो पिन्वातमिषो वृजनेष्विन्द्र वषट्ते विष्णवास आकृणोमि तन्मे जुषस्वशिविष्टहव्यम् वर्धन्तु त्वा सुष्ठुतयो गिरो मे यूयं पात स्वस्तिभिः सदा नः नोमर्तोदयते स निष्यन्यो विष्णव उरुगाया जदाशात् प्रयः सत्रा चापनासा यजात एतावन्तन्नर्यामा विवासात् त्वं विष्णो सुमतिं विश्वजन्यामप्रायुतामेव यावो मतिन्दाः पर्चो यथा नः सुवितस्य भूरेरश्वावतः पुरश्चन्द्रस्य राजः त्रिर्देवः पृथिवीमेषजेतां विचक्रमे शतर्चा सम्महित्वा प्रविष्णोरस्तु तव सस्तवीयान् त्वेषं ह्यस्य स्थवीरस्य नाम विचक्रमे पृथिवीमेषजेतां क्षेत्राज विष्णुर्मनूषेदशस्यन् ध्रुवासो अस्य कीरयोजना स उर्क्षितिं सुजनीमाचकार प्रतत्ते अद्य शीपिविष्टनामार्यजः शंसामि वयुनानि विद्वान् तन्त्वा गृणामि तव समतौ जान् क्षयन्तमस्य रजासः पराके किमित्ते विष्णो परिचक्ष्यं भूत्प्रयद्वा भक्षे शीपिविष्टो अस्मि मा वर्प अस्मदपागूह एतद्यधन्यरूपः समिथे बभूथ
वषक्ते विष्णवास आकृणोमि तन्मे जुषस्व शिविविष्टहव्यम् वर्धन्तु त्वा सुष्ठुतयो गिरो मे यूयं पात स्वस्तिभिः सदा हरिः ॐ।